मंगलः ये चेमागमुरुद्राभितो दिक्षु सिताः सहस्रशो वैशाखुंहेड ईमहे असव्योऽवसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि स दृष्टा मृळयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोहन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्वमुभयोरार्तनियोर्जाम् याश्च ते हस्तैषवः पराता भगवो वपा अवदत्यतनुस्वगं सहस्राक्षसते शते निशेरशल्यानां मुखा शिवो नः सुमना भवा विद्यन्धनुः कपर्धिनो विशल्यो बाणवागुंवता अनेसन्नस्येषव आभुरश्च निषङ्गतिः याते हेतुर्मेडुष्टं हस्ते बभूव तेथनः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानाथताय दृष्णवे उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् ऋणक्ति विश्वतः अथो यैषधिस्तवारे अस्मन्निधेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय नीलवेंशर नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य